पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृकावर्णरूपिणी ॐ पराशक्त्यै नमः ॐ परानिष्ठायै नमः ॐ प्रज्ञानघनरूपिण्यै नमः ॐ माध्वीपानालसायै नमः ॐ मत्तायै नमः ॐ मातृकावर्णरूपिण्यै नमः महाकैलासनिलया मृणालमृदुदोर्लता महनीया तया मूर्तिः महासाम्राज्यशालिनी ॐ महाकैलासनिलयायै नमः ओ महा मृणालमृदुदोर्लतायै नमः ॐ महनीयायै नमः ॐ दयामूर्त्यै नमः साम्राज्यशालिन्यै नमः महा। आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या, महा विद्या।, श्री विद्या काम से विता। श्री त्रिकूटा कामकोटिका ॐ आत्मविद्यायै नमः ॐ महाविद्यायै नमः विद्यायै नमः ॐ कामसेवितायै नमः ॐ विद्यायै नमः त्रिकूटायै नमः ॐ कामकोटिकायै नमः कटाक्ष किङ्करीभूत कमला कोटि सेविता शिरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुप्रभा ॐ कटाक्ष करीभूत लाकोटिसेवितायै नमः ॐ शिरःस्थितायै नमः ॐ चन्द्रनिभायै नमः ॐ स्थायै नमः ॐ इन्द्रधनुप्रभायै नमः हृदयस्थारविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी ॐ हृदयस्थायै नमः विप्रख्याय नमः ॐ त्रिकोणान्तरदीपिकायै नमः ॐ दाक्षायण्यै नमः त्र्यै नमः ॐ दक्षयज्ञविनाशिन्यै नमः